संजीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सभाय नमः। आशीर्वचनम् अपेक्षमाणानां कृते इयम् आशीः क्रियते। ये आशीर्वचनम् अतिरिच्य अधिक कार्यक्रमान् कर्तुम् इच्छन्ति तेषां कृते अपि इतः अन्तर्जालमाध्यमेन आशिषः प्रेष्यन्ते। अवधान विद्या विकास परिषत् संग्रहेण अविविपा इति वक्तुं शक्यते। अविविपा अतः अस्याः अविविपायाः बालिकायाः लघु आशीर्वचनं क्रियते। असौ लालिता पंचवर्षाणि लालिता पंचवर्षाणि लालिता पंचवर्षाणि संस्कारोत्साह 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 धारिणी लालिता पंचवर्षाणि संस्कारोत्साह धारिणी। असौ अविविपा बाला असौ अविविपा बाला भूयात् असौ अविविपा बाला भूयात् भूयात् धर्मकलावती लालिता पंचवर्षाणि संस्कारोत्साहधारिणी। असौ अविविपा बाला भूयात् धर्मकलावती। किंचित् विवरणमपि करोमि। ये शृण्वन्ति ते शृण्वन्ति, ये न शृण्वन्ति ते न शृण्वन्ति, चिन्ता नास्ति। यतः अविविपा इति बालिका पंचवर्षाणि लालिता पंचवर्षपर्यन्तं लालयेत् पंचवर्षाणि 10 वर्षाणि ताडयेत्। प्राप्ते तु 16 वर्षे पुत्रीं मित्रवदाचरेत् पुत्रं मित्रवदाचरेत् इति आधुनिक समन्वयः। पंचवर्षपर्यन्तं लालिता एषा। अत्र बहु दोषाः भवन्ति, बहु गुणाः भवन्ति। दर्शनेन आनन्दः भवति, दर्शन संस्था दर्शनेन आनन्दः भवति, दर्शनेन आनन्दः भवति, दर्शन संस्था द्वारा अपि पोषिता रक्षिता प्रवर्धिता इति कृत्वा लालिता अपि भवति। एवं अनन्तरं पंचवर्षपर्यन्तं दोषगुणाः न गणनीयाः। तत्र मातरः पितरः ये सन्ति
ते अवधान कवयः अवधान पंडिताः ये सन्ति तेव मातापितरः अस्याः पंचवर्षबालिकायाः। इदानीं संस्कार उत्साह धारिणी अवधानकरणार्थं संस्कारः आवश्यकः, उत्साहः आवश्यकः, धारा आवश्यकी। अतः संस्कारं विना बाला वृद्धिं न प्राप्नोति। एवमेव उत्साहं विना बाला वृद्धिं न प्राप्नोति। प्रकटनम् अनन्तरं भवतु वा आशीर्मध्ये एव भवतु वा भवताम् इष्टम्। अत्र समाप्यते, अत्र आशीर्वचनं समाप्तं, प्रकटनं क्रियताम्।